हरि ओं संस्कृत बालाः संस्कृताध्ययनार्थं हार्दं स्वागतम्। अद्य वयम् उपसर्गाणां विषये किञ्चित् जानीमः। उपसर्गेषु प्रथमः उपसर्गः भवति प्र इति। अतः प्र आदिः येषां ते प्रादयः उपसर्गाः अथवा प्रादयः। उपसर्गाणां योजनं कुत्र भवति इत्युक्ते धातोः पूर्वं भवति। अत्र उपसर्गाः एवं भवन्ति। पश्यत, प्र पर अप सम् एवं त्रिवारं वदन्तु। प्र पर अप सम्। अभ्यासः भवेत्। तृतीयं वारम् अदृष्ट्वा वदन्तु, द्विवारं सम्यक् दृष्ट्वा वदन्तु, त्रिवारम् अदृष्ट्वा वदन्तु। कण्ठपाठः भवति। अनु अव निस् निर् दुस् दुर्। अनु अव निस् निर् दुस् दुर्। पुनः अदृष्ट्वा अनु अव निस् निर् दुस् दुर्। प्रयत्नं कुर्वन्तु। वि आङ् नि अधि अपि अति। वि आङ् नि अधि अपि अति। त्रिवारं उक्त्वा कण्ठपाठं कुर्वन्तु। सु उत् अभि प्रति परि उप। सु उत् अभि प्रति परि उप। द्विवारं सम्यक् दृष्ट्वा, तृतीयं वारम् अदृष्ट्वा वक्तुं प्रयत्नं कुर्वन्तु। एवम् आहत्य 22 उपसर्गाः संस्कृते भवन्ति। इदानीम् उपसर्गाणां प्रयोजनं पश्यामः। हरति इत्येकं क्रियापदमस्ति। हरति नाम नयति इत्यर्थः। इदानीम् अत्र अहं प्र इति उपसर्गं योजयामि, तदा तत्पदं भवति प्रहरति। इदानीं पश्यन्तु, हरति इत्यस्य अर्थः नयति इति, किन्तु प्रहरति इत्यस्य अर्थः ताडयति इति भवति। एवम् अर्थव्यत्यासः भवति उपसर्गाणां योजनेन। द्वितीयम् उदाहरणम्, अप इति उपसर्गं योजयामि, तदा पदं भवति अपहरति इति। अपहरति इत्युक्ते चोरयति इत्यर्थः। चोरयति इत्यस्मिन् अर्थे हरति इत्येव क्रियापदम् उपयुज्य उपसर्गाणां साहाय्यं स्वीकृत्य वयं नूतनं पदं रचयामः, अपहरति इति। इदानीं सम् उपसर्गपूर्वकं हरति इति करणेन संहरति इति भवति। संहरति इत्यस्य हन्ति इत्यर्थः। एवं हरति इत्येव पदं संहरति इति भिन्नार्थके अत्र प्रयुक्तम्। पुनश्च आङ् इति उपसर्गः अस्ति। तत्र ङकारः न दृश्यते, किन्तु उपसर्गे ङकारः अवश्यं भवत्येव। योजनेन आहरति इति भवति। यथा आगच्छति, आनयति इत्यादिषु। आहरति इत्यस्य अर्थः आनयति इत्येव। हरति, नयति, आहरति, आनयति एवं विरुद्धार्थमेव यच्छति उपसर्गयोजनेन। अग्रिमम् एकम् उदाहरणं पश्यामः। परि इति उपसर्गयोजनेन परिहरति इति भवति पदं। परिहरति नाम समस्यायाः परिहारं करोति, परिहरति इत्यर्थः। एवम् उपसर्गाणां योजनेन अर्थाः भिन्नाः भवन्ति। कश्चन श्लोकः अत्र विद्यते। उपसर्गेण धात्वर्थो बलादन्यत्र नीयते। प्रहाराहार संहार विहार परिहारवत्। यथा मया कानिचन उदाहरणानि दर्शितानि, तथैव उपसर्गेण धात्वर्थाः बलादन्यत्र नीयन्ते। कदाचित् अर्थः भिन्नः भवति, कदाचित् अनुवर्तते। अग्रिमः श्लोकः अस्मिन् विचारे कथयति। धात्वर्थं बाधते कश्चित्, कश्चित् तमनुवर्तते। विशिनष्टि तमेवार्थम् उपसर्गगतिस्त्रिधा। एवम् उपसर्गाणां गतिः त्रिधा भवति इति एतस्य श्लोकस्य भावः भवति। नाम कदाचित्
त्वर्थमेव बाधते, कदाचित् तम अर्थम अनुवर्तते, कदाचित् विशिष्टरूपेण दर्शयति। एवं धात्वर्थाः भिन्न भिन्न रूपेण यथा परिवर्तिताः भवन्ति तथा उपसर्गाः कुर्वन्ति इति अत्र उक्तमस्ति। अग्रे वयम् उपसर्गयुक्तान् शब्दान् पश्यामः। यत्र प्र इति उपसर्गः वर्तते, उदाहरणानि पश्यत। प्रकटः, प्रकटनं, प्रकम्पः, प्रकरः, प्रकरणम्। अत्र सर्वत्र प्र उपसर्गः वर्तते। परा उपसर्गः कथं भवति? पराकरणं, पराक्रमः, परागः, पराजयः, पराजितः। एतेषु उदाहरणेषु परा उपसर्गः वर्तते। इदानीम् अप उपसर्गयुक्त शब्दाः एवं भवन्ति। अपकर्षः, अपकारः, अपकारकः, अपक्षयः, अपगतिः। सम उपसर्गपूर्वकं पदं कथं दृश्यते? पश्यत। समयः, समन्वयः, समवतारः, समागमः, समाचयनम्। अत्र सम उपसर्गः विद्यते। अनु उपसर्गपूर्वक पदानि एवं सन्ति। अनुकरणम्, अनुपानम्, अनुपालनम्, अनुप्रयोगः, अनुप्रासः। एवमेव अव इति उपसर्गपूर्वकं पदं कथं भवति? अत्र कानिचन उदाहरणानि सन्ति। अवकर्तनम्, अवकाशः, अवकर्षणम्, अवकुञ्चनम्, अवकृष्टः। निस् उपसर्गयुक्तं पदं निस्तारकः, निस्संक्रामकः, निस्संक्रमणं, निष्कारणं, निश्चितः। निरभ्यासः, निराकारः, निरामयः, निरुत्साहः, निराहारः। दुस् उपसर्गः यत्र भवति तत्र एवं पदानि भवन्ति। दुष्कृत्यं, दुष्पतनं, दुष्प्रकाशः, दुष्प्रवृत्तिः, दुष्कीर्तिः। दुर् उपसर्गपूर्वकं पदम् एवं भवति। कानिचन उदाहरणानि पश्यत। दुर्गतिः, दुरतिक्रमः, दुरवगमः, दुराचारः, दुराक्रमणम्। वि उपसर्गः विक्रमः, विकम्पनं, विकर्षणं, विकरणं, विकारः। अग्रे आङ् उपसर्गयुक्तानि पदानि एवं भवन्ति। आकलनम्, आकारः, आकृतिः, आक्रान्तः, आकम्पनम्। उपसर्गः आङ् इति, किन्तु ङकारः अत्र न दृश्यते। नि उपसर्गयुक्तानि पदानि। निक्षेपः, निगमनं, निगदितं, निदानं, निधिः। अधि उपसर्गः अत्र विद्यते। पश्यत। अधिकरणम्, अधिकारः, अधिकृतम्, अधिकृत्य, अधिक्रमणम्। अपि उपसर्गयुक्तानि पदानि। अपि करोति, अपि पाठः, अपिधानम्। अति उपसर्गयुक्तानि पदानि। अतिकर्षणम्, अतिक्रमणम्, अतिक्रान्तः, अतिदेशः, अतिदानम्। सु उपसर्गयुक्तानि पदानि। स्वागतं, सु आगतं, स्वागतं, सूक्तिः, सुविख्यातः, सूक्तं, सुनिश्चयः। अग्रे पश्यत। उत् उपसर्गयुक्तानि उदाहरणानि। उच्चारणम्, उच्चलितः, उच्छिष्टः, उच्छेदः, उच्छ्वसनम्। इदानीम् अभि उपसर्गयुक्तानि पदानि। अभिघातः, अभिजातः, अभिज्ञानम्, अभिधेयः, अभिनीतः। प्रति उपसर्गयुक्तानि पदानि। प्रतिकारः, प्रतिकर्षः, प्रतिकारः अथवा प्रतीकारः इति उभयथापि दृश्यते। प्रतिकृतं, प्रतिक्रमः। परि उपसर्गयुक्तानि उदाहरणानि। परिकर्षणं,
परिकीर्णः, परिकोपः, परिक्रमः, परिक्रयः. उपसर्गयुक्तानि पदानि उपकरणम्, उपगतिः, उपक्षयः, उपक्षेपः, उपग्रहः. एवं 22 उपसर्गयुक्तानि कानिचन उदाहरणानि मया अत्र दत्तानि. भवन्तः अपि यदा कदापि पाठं पठन्ति, काव्यं पठन्ति अथवा कथां पठन्ति तदा उपसर्गान् स्मृत्वा तत्र के उपसर्गाः सन्ति इति अवलोकनं कुर्वन्तु. इदानीं गृहे एव एवम् अभ्यासार्थं भवन्तः स्वयं प्रयत्नं कुर्वन्तु. अत्र दत्तेषु पदेषु के उपसर्गाः सन्ति इति भवन्तः जानन्तु. अनन्तरं कमेंट बॉक्स मध्ये लिखन्तु. प्रतिस्पन्दद्वारा भवन्तः अपि उपसर्गानाम् अध्ययनं कुर्वन्तः सन्ति, उपसर्गान् जानन्ति इति युष्माकं प्रतिस्पन्दद्वारा कृपया सूचयन्तु. अनुकरोति कः उपसर्गः अस्ति? उपविशति अत्र कः उपसर्गः अस्ति? उद्धरणम् इत्यत्र उपसर्गः कः? अभ्यागच्छति अत्र उपसर्गः कः? दुराचरति अत्रापि उपसर्गः अस्ति वा? कः उपसर्गः अस्ति अथवा कति उपसर्गाः सन्ति इत्यपि भवन्तः वक्तुं प्रयत्नं कुर्वन्तु. प्राप्नोति अत्रापि कः उपसर्गः? विकारः कः उपसर्गः अस्ति? अतिशेते अत्रापि कः उपसर्गः युष्माभिः तत्र दृश्यते इति कृपया सूचयन्तु. एवम् उपसर्गाणां विषये कश्चन विचारः अत्र प्रस्तुतः वर्तते. भवन्तः एवमेव संस्कृतस्य अध्ययनं निरन्तररूपेण कुर्वन्तु. सदापि शुभमस्तु. सुसंस्कृतव्यवहारं कुर्मः, संस्कृतेन व्यवहारं कुर्मः. धन्यवादः. पुनः मिलामः.